ఓం శ్రీమాత్రే నమః. చతుర్భిः శ్రీకంఠైः శివయువతిభిः పంచభిరపి ప్రవిన్నాభిः శంభో నవభిరపి మూలా ప్రకృతిభిः చతుశ్చత్వారింశత్ వసుదళకళా శత్రివలయా త్రిరేకాభిసార్తం तव शरणकोणा परिणताः त्वदीयं सौन्दर्यं तुहिनगिरिकन्ये तुलयितुं कवीन्द्राः कल्पन्ते कथमपि विरिञ्चि प्रभृतयः यदा लोकौ सुख्या अमरललना यान्ति मनसा तपोमि दुष्प्रापामपि गिरिससायुज्य पदवीं नरं वर्षीयांसं नयनविरसं नर्मसुजडं तवापाङ्गालोके पतितमनुधावन्ति शतसः गलाद्वेणीबन्धाः कुचकलसविसस्रसिचया हठात्रुट्यत्काञ्चो विगलितदुकूला युवतयः स्थितौ षट्पञ्चाशत् द्विसमधिकपञ्चाशदुदके हुतासे द्वाषष्टि चतुरधिकपञ्चाशदनिले दिवि द्विषट्त्रिंशत् मनसि च चतुष्षष्टिरिति ये मयूकास्तेषामप्युपरि तव पादाम्बुजयुगम् शरज्योत्स्ना शुद्धां शशियुतजटाजूटमकुटां वरत्रासत्राणा स्फटिकगुटिका पुस्तककरां सकृन्नत्वा नत्वा कथमिव सतां सन्निदधते मधुक्षीराद्राक्ष मधुरी मधुरीना पणितयः कवीन्द्राणां चेता कमलवनबालातपरुचिं भजन्ते ये सन्तः कतिचिदरुणामेव भवति विरिञ्चि प्रेयस्या स्तरुणतरशृङ्गारलहरी गभीराभिर्वाग्भिः विदधति सतां रञ्जनममी सवित्रीभिर्वाचां शशिमणि शिलाभङ्गरुचिभिः वसिन्याद्याभिस्त्वां सहजननि सञ्चिन्तयति यः सकर्ता काव्यानां भवति महतां भङ्गिरुचिभिः वचोभिर्वाग्देवी वदना कमलमोदमधुरैः तनुच्छायाभिस्ते तरुणतरणि श्रीसरणिभिः दिवं सर्वमूर्वी मरुनिमणिमग्नां स्मरति यः भवं तस्यात्रस्य ध्वनहरिणशालीननयनाः सहोर्वस्यावस्य कतिकतिना गीर्वाणागणिकाः मुखं बिन्दुं कृत्वा उचायुगा मदस्तस्य तददो हरार्तं ध्यायेद्यो हरमहिषिते मन्मदकलां ससत्या संक्षोभं नयति वनिता इत्यतिलघु त्रिलोकीमप्यासु भ्रमयति रविं दुस्तनयुगां हिरन्तीमङ्गेभ्यः किरणनि कुरुम्बामृतरसम्
हृदि त्वामादत्ते हिमकरशिलामूर्तिमिव यः ससर्पाणां दर्पं समयति शकुन्ताधिप इव ज्वराप्लुष्टां दृष्ट्या सुखयति सुधाधारा शिरया।